कारणेभ्यः अहं मासद्वयात् व्याकरणस्य पुस्तकस्य स्पर्शमपि न कृतवान्। अतः भवतां कक्षामपि अहम् अत्र आगन्तुम् असमर्थः जातः। वस्तुतः अत्र ममापि दुःखमस्ति, परन्तु परिस्थितिः तथा सम्पन्ना अस्ति। एवं भवन्तः दरिद्रमत्र चिन्तनं कुर्वन्ति इति अहं चिन्तयामि। నేను రాకపోయినా నేను అప్పుడు చింతన ప్రతిరోజు చేశారు. तदेव एवं सर्वेपि आगच्छन्तः आसन् वा मित्र पृथक्? ओहो उत्तमम् अत्युत्तमम्। वस्तुतः अहं लज्जाम् अनुभवामि। मम व्याकरणपुस्तकस्पर्शः अपि मासद्वयात् नास्ति। भवन्तः प्रतिदिनं द्विवारं त्रिवारं मिलित्वा अपि चिन्तनं कुर्वन्ति, अभ्यासं कुर्वन्ति इत्युक्ते मातः प्रमोदस्य स्थानं। दुःखम् अस्ति, सन्तोषः अपि अस्ति मम। परन्तु भवताम् अस्मिन्नपि वयसि एतावत् उत्साहः अस्ति, अत्र अत्यन्तं सौभाग्यम्। एवम् अदृष्टं सौभाग्यं गुरुणाम् आशिषः सर्वम्। नमस्कारः। वस्तुतः अहम् अद्यापि कस्यापि पुस्तकस्य स्पर्शम् अकृत्वा एव अत्र आगतः अस्मि। वयं कुत्र किं सूत्रं दृष्टवन्तः इति चेत् अहं वस्तुतः सम्यक् न स्मरामि, यतः पुस्तकस्य स्पर्शाभावः एव तत्र कारणं। पुस्तकस्य स्पर्शाभावः इत्युक्ते व्याकरणपुस्तकस्य स्पर्शाभावः। अथवा भवन्तः अन्यत् किमपि वा? ओहो, कुत्र? ओहो, यदापि दूषणालोचने चेत् सूत्रं वा? अन्योपि दृश्यन्ते एकं क्षणम् उद्घाटयामि। यदादिषु अनालोचने कञ्च सामान्यन्योश्चेति वक्तव्यं। सदृशः अन्यादृशः सोऽपि वाच्यः तादृक्षः सदृक्षः अन्यादृक्षः इत्यारभ्य द्रष्टव्यं वा? तत्पूर्ववर्तीनि सूत्राणि केपि किमपि वक्तुम् इच्छन्ति वा? स्थूल फलित नखान्तप्रियेषु चेत्येषु अच्वो पुण्यकरणं किम्?
च्यर्थः तत्र भवेत् परन्तु चिः मा भूत् च्यर्थेषु आच्वौ च्यर्थः तत्र भवेत् चिप्रत्ययः मा भूत् धातोः परत्वेन कर्तरिभवः किञ्चित् कुर्वन्ति इदं सर्वं वयं दृष्टवन्तः वा अहं किमपि न स्मरामि वस्तुतः किमपि न स्मरामि पुरुषोऽनुकटे क्विन् वृद्धिप्रथृत्सु अनाच्यः आच्यः भवति अनाच्यः आच्यः भवति आच्यं भविष्यति आच्यं भावुकः पुरुषोऽनुकटे क्विन् कृतस्तुतु कृतस्तुतु कार्यचित्तम् तेजादिषु एतेषु उपपदेषु अनुपसर्जयन्ति वा ओ अनुपसर्गे तथा नास्ति इदं सूत्रं समासाधिकारे नास्ति खलु कुत्र अस्ति सा पङ्क्तिः अत्र येषु चर्चेषु अत्यन्तेषु कर्मसु उपपदेषु पुनः किं स्यात् अनाच्यम् आच्यं कुर्वन्त्यनेन अनाच्यं कर्मणि आच्योक्यम् आच्ये कुर्वन्त्यनेन इह प्रत्ययसामर्थ्यात् युडपि न इति काशिका यह प्रच्छेदसामर्थ्यात् युडपि न इति काशिका भाष्यमध्ये तु युत् स्यादेव आच्वमिति उत्तरार्थम्
अच्वौ इत्यत्र परिच्छेदः अस्ति। अच्वौ इति परिच्छेदः अस्ति इति कृत्वा तथा उक्तं चेत् सा पङ्क्तिः कुत्र अस्ति एकवारं वदन्तु। अहम् एकं क्षणम्, अहं पुस्तकम् उद्घाटयामि। वस्तुतः कारिकां वा कौमुदीं वा व्याकरणस्य किमपि पुस्तकमहं पृष्टवान् एव। अतः तत्र वस्तुतः इदानीं भ्रमः अपि नास्ति। भ्रमस्यापि भावनाय किञ्चिदपेक्षितं बुद्धौ। भ्रमः भवेत् इत्युक्ते किञ्चित् ज्ञायते चेदेव भ्रमः। किमपि न ज्ञायते तर्हि भ्रमस्यापि अवकाशः नास्ति, ज्ञानस्यापि नास्ति एव। अस्माकं समीपे भवेत्, मध्ये भवतु नामापि भवतु। आर्षोद्यते अभूत् तथा विषये इत्यर्थः। अत्र विप्रत्ययसत्त्वा न क्युनिति भावः। ननु लुडपवादभूत क्युनभावपक्षे उत्सर्गभूतः ल्युट् कुतो न इत्याह इहेति। यदि लुडपवादक्युनभावे उत्सर्गभूतो ल्युट् स्यात् तदा क्युन् इति अनर्थकः। च्वन्ते उपपदे क्युन् ल्युटोः रूपे विशेषाभावः न च क्युनि ल्युटि तदभावः इत्यस्ति विशेषेषु वाच्यं। विप्रत्यान्तस्य अव्ययत्वेन क्युनि सत्यपि हुम् अभावात् आरोग्यशीलजन्तस्य इत्यत्र अनव्ययस्य इत्यनुवृत्तेः। एवं च अच्वौ इति च्यन्ते उपपदे क्षणः विशेषसामर्थ्यात् क्युनभावेपि क्युनभावे ल्युडपि न इति विज्ञायते इति काशिकादिमतम् इत्यर्थः। एवं च अच्वौ इति च्यन्ते उपपदे क्युन् प्रतिषेधः क्युन् अभावपक्षे ल्युडभावार्थः इति स्थितम्। भाष्ये क्युनि विप्रत्ययविषेधानर्थक्यं ल्युट्खुनः अविशेषात् उमद्विच्येन्न अभियत्वात् इत्यादि संदर्भेण अच् विग्रहणं क्युन् विधौ प्रत्याख्याय अच्वौ इत्युत्रार्थम् इत्युक्तम्। तन्मध्ये च्वन्ते उपपदे क्युना मुक्ते ल्युट् स्यादेव इत्यर्थः। काशिकायां द्रष्टव्यं। वस्तुतः वाङ्मयं विभक्तीनां वचनं नास्ति। एकं क्षणम् अहं काशिकाम् उद्घाटयामि। एकं क्षणम्। वस्तुतः अहम् इदं दृष्टवन्तः इति न स्मरामि एव। इदं वयं दृष्टवन्तः वा? मम सर्वमपि वस्तुतः मम बुद्धौ किं द्रष्टव्यं किं दृष्टम् इत्यपि बुद्धौ किमपि नास्ति। सर्वमपि तमः एव प्रविष्टमस्ति। एकं क्षणम्। इजादे स्वन्नः अस्तु। अस्माकं यत्र पाणिगदाडिको शिल्पिनी इति सूत्रं वयं दृष्टवन्तः इति बुद्धिः अस्ति तर्हि तदनु पश्यामः। अन्यथा अस्मादेव पश्यामः। भवतां प्रश्नः अत्र अस्ति इति कृत्वा अस्माकं पश्यामः। पाणिगदाडिको शिल्पिनी हन्ते तर्कु तिलोपः घत्वं च निवर्त्यते। पाणिघ ताडघ सत्यं। पाणिकादयोः उपपदयोः पाणिघः ताडघः शिल्पिनी किं परिघातः पाणिघातः ताडघातः राजः उपसंख्यानं राजानं हन्ति राजकः राजकः उपसंख्यानं नाम राजन् इत्युपपदे पूर्वकेऽपि पूर्वकाधनधातुरपि टक् प्रत्ययः भवति इति वक्तव्यं। राजानं हन्ति इत्यर्थे राजन् इत्युपपूर्वक धातोः टक् निपातनमपि अनेनैव इति।
टक् प्रत्ययः एव न टक् प्रत्यये सन्नियोगतया अत्र घकारादेशः अपि निपात्यते एवं काशिका तदेव काशिकामपि उद्घाटनं सङ्गणके पुस्तके दृष्टे चेदेव मम आनन्दः भवति वेब्सैट् तु अपेक्षितं यदा वयं ज्ञाने भवामः तदा इदानीम् अहं गृहे एव अस्मि कृत्वा पुस्तकम् उद्घाटयितुं शक्नोमि मम सङ्गणके यदि तादृशस्थितौ वयं स्मः तर्हि अवश्यं तदेव उत्तमम् एवम् अत्र आरभ्यते पुस्तकम् उद्घाटयामि छायापत्रेषु सत्यं पञ्चपञ्चाशत् आशिषः आद्यादिषु कर्मसु उपदेशु च्यर्थेषु अच्यन्तेषु करोतेः धातुः करणे कारके किं प्रत्ययो भवति च्वेर् विकल्पेन विधानात् द्विधा च्यर्थाः च्यन्ताः अच्यन्ताश्च तत्र च्यन्ताः परिदस्यन्ते अनाद्यम् आद्यं कुर्वन्त्यनेन अनाद्यं करणं सुगमं करणं स्थूलं करणं फलितं करणं नग्नं करणं अङ्गं करणं प्रियं करणं भवतु च्यर्थेषु आद्यं तैलेन कुर्वन्ति अभ्यञ्जयन्ति इत्यर्थः प्रकृतेः अविवक्षायाम् अभूतप्रादुर्भावेति अभूतप्रादुर्भावं प्रति उदाहरणं भवति अत्वादित्यम् आज्यीकुर्वन्त्यनेन ननु च क्षुणामुक्ते दृढा भवतीयं अन्यः विषयः एवम् अत्र किमुक्तं काशिकामूले इत्युक्ते आद्यादिषु कर्मसु उपदेशु च्यर्थेषु अच्यन्तेषु करोते धातोः करणे कारके क्विन् प्रत्ययो भवति आद्यादिषु आद्य सुभग स्थूल इत्यादिषु कर्मसंज्ञकेषु उपपदेषु कृधातुः क्विन् प्रत्ययो भवति इदानीं कृधातुः किं प्रत्ययः भवति इति सिद्धम् आद्यादिषु कर्मसंज्ञकेषु उपपदेषु इति सिद्धम् इदानीम् आद्यादिषु इत्यस्य किञ्चित् विशेषणम् आद्यादयः कीदृशानि उपपदानि भवेयुः इत्युक्ते च्यर्थेषु नाम च्यर्थविशिष्टेषु च्यर्थः च्विः नाम च्विः अर्थः यस्य सः च्यर्थः तेषु च्यर्थेषु च्विर्नाम लुप्तस्थियोगे सम्पद्यकर्तरि च्विः अभूततद्भावे कुत्वस्थयोगे च कर्मणि च्विः इति पृथक् सूत्रमस्ति क्वचित् पुस्तकेषु केवलं कुत्वस्थयोगे सम्पद्यकर्तरि च्विः इति सूत्रमस्ति अभूततद्भावे इति वक्तव्यम् इति वाक्यमस्ति एतदेव भाष्यसमर्थार्थः इति अत्र उच्यते सम्पद्यकर्तरि च्विर्भवति सम्पद्य कुत्वस्थयोगे सम्पद्यकर्तरि च्विः पृधातोः भूधातोः असुधातोश्च योगो यदा भवति तदा सम्पद्यमानः कर्ता इत्यर्थः यदा भवति तदा चित् प्रत्ययः भवति सम्पद्यकर्तरि च्विः नाम सम्पद्यमानः कर्ता कदा सम्पद्यते इति व्यवहारः कदा भवति इत्युक्ते इतः पूर्वं यत् नास्ति तस्य इदानीं स्थितिः उद्भवति तर्हि तदा सम्पद्यमानत्वं भवति
इतः पूर्वं कश्चन धर्मः वा काचित् क्रिया वा कश्चन गुणः वा नास्ति इदानीं तत्र तत् समुत्पन्नम् यदा इतः पूर्वम् अविद्यमानस्य पुनः उत्पत्तिः इत्युच्यते तदा तत्र सम्पद्यमानत्वं भवति यदि वस्तुतः तत्र वर्तते तर्हि तत्र सम्पद्यमानत्वं किमर्थं भवति कथं वा भवति इदानीं कश्चन गुणः पूर्वतः एव अस्ति इदानीं तस्य सम्पद्यमानत्वम् इति वक्तुं न शक्यते यदा कश्चन गुणः अविद्यमानः पूर्वं भवति इदानीं तत्र सम्पद्यमानत्वं भवति तर्हि तदा वक्तुं शक्यते अथवा इतः पूर्वं कश्चन गुणः आसीत् परन्तु कालान्तरेण सः गुणः अपावृतः एवम् अपावृतस्य तादृशविशेषस्य पुनः सम्पद्यमानत्वं भवति उदाहरणेषु तथापि अस्ति उदाहरणानि तत्र किं विचिन्त्य इत्युक्ते शुक्लीकरोति पटं शुक्लीकृत्य वस्त्रम् इत्यादिकम् नाम शुक्लीकृत्य इत्यत्र द्विधा सम्भवः वस्तुतः कश्चन पटः उत्पादनवेलायामेव पीतः अस्ति केनचित् वर्णविशेषरागद्वारा तत्र शुक्लत्वं सम्पाद्यते तदा शुक्लीकृत्य पटं यच्छति इति व्यवहारः एकः तथा नास्ति वस्तुतः सः शुक्ल एव पटः मृदा सङ्कलनं जातमिति कृत्वा इदानीं तस्य वर्णान्तरत्वं सम्पन्नम् इदानीं वस्त्रक्षालनद्वारा तत्र पुनः शुक्लत्वम् आनीयते इति स्थितिः इति अन्या स्थितिः प्रथमस्थितौ तावत् पूर्वं शुक्लत्वमेव नास्ति इदानीं तत्र शुक्लत्वम् अन्यवर्णरागद्वारा सम्पाद्यते द्वितीयस्थितौ वस्तुतः तत्र शुक्लत्वम् इतः पूर्वमपि आसीत् परन्तु मालिन्यादिवशात् तत्र शुक्लत्वम् अपावृतमस्ति तथा नाम अपावृतं शुक्लत्वं पुनः चालनादिव्यापारेण बहिरानयति एवञ्च अत्र उभयतः सम्पद्यमानत्वं दृश्यते इदानीं सम्पद्यकर्तरि द्विः इत्युक्ते यदा तत्र वस्तुतः शुक्लत्वमेव भवति तदा तत्र शुक्लत्वसम्पादनमिति वक्तुं न शक्यते सम्पादनमिति कुत्र भवति इत्युक्ते यत्र तादृशगुणः वा धर्मः वा तात्कालिकत्वेन वा शाश्वतकत्वेन वा न भवति तदा तत्र सम्पद्यमानत्वम् इति वक्तुं शक्यते वस्तुतः सः गुणः अस्ति तर्हि तथा वक्तुं न शक्यते अतः तत्र वार्तिककारैः किमुक्तम् अभूततद्भावे इति वक्तव्यम् अभूतः तद्भावः इतः पूर्वं स गुणः तत्र अभूतः विद्यमानः इदानीं तथा अविद्यमानम् अभूतं इदानीन्तनव्यापारेण सम्पादयति इत्यर्थे अयं चिप्रत्ययः भवति इति तत्र उच्यते एवञ्च इदानीं किं जातं तत्र अभूततद्भावे ऊर्ध्वस्थियोगे चिप्रत्ययः भवति इति तत्र स्थितम् इदानीम् अत्र किं स्वीकृतम् आद्यादिषु कर्मसंज्ञकेषु उपपदेषु आद्यादिषु कर्मसंज्ञकेषु उपपदेषु व्यर्थविशिष्टेषु व्यर्थे इति एकवचने वक्तुं वयं प्रत्येकमन्वयं कृत्वा व्यर्थविशिष्टेषु इति वदामः तावदेव व्यर्थविशिष्टेषु आद्यादिषु कर्मसु उपपदेषु क्विन् धातोः क्षुप्रत्ययः क्षम्यतां क्षुत् प्रत्ययः भवति क्यू प्रत्ययः भवति वस्तुतः इदम् अत्यन्तम् उत्कृष्टम् सूत्रमस्ति इदानीमेव बुध्यते यतः इदानीम् अच्वम् इति यदि नास्ति तर्हि क्लेशः किं स्यात् इत्युक्ते अच्ववित्यस्य अभावे च्वि इति तद्धिते अस्ति इति कृत्वा तद्धितान्तात् कृत्प्रत्ययस्य उत्पत्तिः स्यात् वस्तुतः तथा तद्धितान्तात् कृत्प्रत्यय उत्पत्तिः व्यावक्रोशी व्यावहारी इत्यादिषु अस्ति वयं तत्र दृष्टवन्तः व्यावक्रोशी व्यावहारी सूत्रं किमस्ति तत्र तद्धितान्तात् न तथा नास्ति क्षम्यतां कृदन्तात् तद्धितोत्पत्तिः अस्ति
तत्र पाक्त्रिमम् इत्यादिषु पचेः त्रिः इति सूत्रेण पचधातुः विप्रत्ययः उच्यते तत्र त्यन्तस्य त्यन्तगमप्रत्ययः तत्र उच्यते पाक्त्रिमम् इति तत्र सिद्ध्यति नाम कृदन्ता तदितोत्पत्तिः अन्यत्र दृष्टा कृदन्तं निमित्तीकृत्य स्वार्थी तदितप्रत्ययः तत्र तदितप्रत्ययाधिकारे उच्यते परन्तु अत्र का स्थितिः अस्ति इत्युक्ते तद्धिताधिकारे विद्यमान प्रत्ययः अत्र निमित्तत्वेन दृश्यते व्यर्थे इत्युक्तमिति कृत्वा व्यर्थः भवेत् इत्युक्ते किं भवेत् च्युत् प्रत्ययः भवति चेदेव व्यर्थः भवति च्युत् प्रत्ययः नास्ति तर्हि व्यर्थः इति कथं वक्तुं शक्यते इति कृत्वा च्युत् प्रत्ययः अस्ति चेदेव च्युत् प्रत्ययान्तात् अथवा च्युत् प्रत्ययान्तेषु आद्यासु कर्मसु उपपदेषु क्विन् धातोः च्युत् प्रत्ययः भवति इति वक्तुं शक्यते अतः अस्ति इति कदा ज्ञायते च्युत् प्रत्ययः दृश्यते तर्हि ज्ञायते च्युत् प्रत्ययः दृश्यते तर्हि व्यर्थः अस्ति इति ज्ञायते च्युत् प्रत्ययः नास्ति तर्हि च्वेः अभावात् अत्र व्यर्थः अपि नास्ति इति बुद्धिः एवं सत्यं तदर्थमेव अत्र अच्वेव इत्युक्तं यदि एवं भवदुक्तैः तदेव वयम् इदानीम् उत्पादयितुम् एतावन्तं श्रमं कृतवन्तः इदानीं च्विप्रत्ययः अस्ति चेदेव अर्थः इति नास्ति अर्थः अर्थनिमित्तीकृत्य प्रत्ययः प्रयुज्यते प्रत्ययं निमित्तीकृत्य अर्थः इति अस्माकं सिद्धान्तः अर्थः अनादेः कालात् वर्तते प्रत्ययः अनादिकालात् वर्तते वक्तुं न शक्यते अतः अत्र पाणिन्याचार्यैः विनिश्चिते अच्वोक्ति कथनद्वारा च्युत् प्रत्ययः नास्ति चेदपि व्यर्थः अस्ति इति उच्यते तदेव अत्र काशिकाकारैः मूले उच्यते इदानीम् एकवारं काशिकापङ्क्तिं पठामः तदा भवतामपि मया यद् वक्तुं यत्नः कृतः भवद्भिः अवगम्यते अत्र काशिकामूले किम् उक्तम् प्रत्ययः अन्यः भागर्थो अनादि परन्तु प्रत्ययः वाचि साक्षात् न प्रविशति भागर्थ इत्यत्र वाक्पदेन कल्पितप्रत्ययस्य ग्रहणं नास्ति प्रत्ययानां कल्पितः अर्थः प्रकृतः शास्त्रिकः वास्तविकः अर्थः प्रत्ययानां नास्ति भागर्थः संपृक्तः इत्यत्र कल्पितार्थस्य ग्रहणं नास्ति यतः बहुना कल्पनमेव अतः भागर्थः संपृक्तः इत्यस्य अत्र भागर्थः संपृक्तः इत्यस्ति इति कृत्वा केवलं भागर्थः संपृक्तः इत्यत्रैव न बहुषु अन्यग्रन्थेषु एवमेव अस्ति शब्दार्थो सर्वात्मना विश्वो भवतः अर्थं विना शब्दः शब्दं विना अर्थः नैव भवति सत्यं परन्तु तत्र शब्दे प्रत्ययः नान्तर्भवति यतः प्रत्ययः अनादिर्नास्ति भाषा अनादि परन्तु भाषायां विद्यमानं कल्पनम् अनादि इति वयं वक्तुं न शक्नुमः अनादि इत्युक्ते तत्तत् व्याकरणमस्ति चेत् तद् विद्यते तदेकं तन्नास्ति मम तात्पर्यं प्रत्ययः वस्तुतः अर्थवान् नास्ति यतः यदि प्रत्ययः अर्थवान् उच्यते तर्हि प्रत्ययम् अजानानः अपि प्रत्ययम् अजानानः न प्रयुञ्जीत प्रत्ययं यः न जानाति सोऽपि प्रयुञ्जते भाषां यः मातृभाषां व्यवहरति सः प्रत्ययम् अजानानः अपि प्रयुङ्क्ते एव अतः प्रत्ययः लौकिकार्थवान् नास्ति प्रत्ययः लौकिकार्थवान् नास्ति इति कृत्वा अत्र भागर्थः इत्यत्र वाक्पदेन प्रत्ययभिन्नस्य ग्रहणम् अयं विषयः कथं पाणिन्याचार्याः दर्शयन्ति इत्युक्ते अच्वो इत्यनेन दर्शयन्ति अच्वो अस्मिन् सूत्रे अच्वो इति पदं किं सूचयति इत्युक्ते च्विप्रत्ययः नास्ति चेदपि च्विप्रत्ययार्थः अस्ति चेदेव
चिप्रत्ययार्थविशिष्टेषु एतेषु कर्मसंज्ञकेषु पदेषु कृञ्धातुः कृञ्धातुः भवति इति उच्यते। यदि अत्र अच्वमिति नास्ति तदा चिप्रत्ययान्तः सर्वदा व्यर्थं बोधयितुं सर्वदा चिप्रत्ययः भवेदेव। यदि चिप्रत्ययः अस्ति चेदेव च्यर्थः युज्यते, चिप्रत्ययः नास्ति तर्हि च्यर्थः न उच्यते इति स्थितिः भवति। तदा अच्वमिति अस्मिन् सूत्रे व्यर्थमेव। अतः अस्मिन् सूत्रे अच्वमिति इति प्रतिषेधः किं ज्ञापयति इत्युक्ते प्रत्ययाभावेपि प्रत्ययार्थः भवत्येव इत्यर्थं ज्ञापयति। अतः तद्धिताधिकारे विकल्पेन उक्तः इति कृत्वा विकल्पेन अत्र द्विप्रत्ययस्थितिः द्विप्रत्यय अभावस्थितिः उभयमपि भवति। यदा द्विप्रत्ययस्थितिः भवति तदा अयं द्विप्रत्ययः न भवति। यदा द्विप्रत्ययः न तिष्ठति द्विप्रत्यय अभावः भवति तदा अयं द्विप्रत्ययः भवति इति उच्यते। तदेव अत्र काशिकाकाराणाम् आशयत्वेन भासते। मूलमेकवारं दृष्ट्वा तदनन्तरं व्याख्यानं पश्यामः। आद्यादिषु कर्मसु उपदेषु व्यर्थेषु अच्व्यन्तेषु करोतेः धातोः करणे कारके कृञ्प्रत्ययो भवति। एतावत्पर्यन्तं सर्वेषां स्पष्टमस्ति इति मन्ये। च्वेः विकल्पविधानात् द्विविधाः च्व्यर्थाः च्यन्ताः अच्व्यन्ताश्च। च्वेः विकल्पेन विधानात् तद्धिताधिकारे समर्थानां प्रथमाध्वा इति महाविभाषा वर्तते। तया विभाषया प्रायः सर्वे तद्धिताः विकल्पेन भवन्ति। इदानीं तत्र तद्धितप्रत्ययेषु अन्यतमः प्रत्ययः वर्तते च्युप्रत्ययः। एवञ्च अयं च्युप्रत्ययः अपि विकल्पः इति सिद्ध्यति। च्वेः विकल्पेन विधानात् द्विविधाः च्व्यर्थाः। च्व्यर्थाः द्विविधाः। द्विप्रत्ययः अस्ति चेदपि च्व्यर्थः भवति, द्विप्रत्ययः नास्ति चेदपि च्व्यर्थः भवति। तदेव अत्र उच्यते च्यन्ताः अच्व्यन्ताश्च। च्यन्ताः इत्युक्ते च्युप्रत्ययान्ताः च्व्यन्ताः। अच्व्यन्ताः च्युप्रत्ययरहिताः परन्तु अभूततद्भाव विशिष्ट सम्पद्यमान कर्तृबोधकाः। अभूततद्भावः अत्र इदानीमपि अस्ति। च्युप्रत्ययः नास्ति इति कथनमात्रेण अभूततद्भावः नास्ति इति नास्ति। कृष्णमहोदयैरपि तदेव किं शब्दशक्तिस्वाभावया तैः गृहीतं। शब्दशक्तिस्वभावः एवमस्ति। सर्वेपि स्पष्टमिति नाम ज्ञातमिति मन्ये। तत्र च्यन्ताः परिदस्यन्ते। यत्र द्विप्रत्ययान्त आद्यादि कर्मसंज्ञकानि भवन्ति तादृश द्विप्रत्ययान्त आद्यादिषु कर्मसंज्ञकेषु उपपदेषु कृञ् धातोः कृञ् प्रत्ययः न भवत्येव। यदा द्विप्रत्ययः नैव भवति तदा एव अयं कृञ् प्रत्ययः भवति इति। तत्र च्यन्ताः परिदस्यन्ते। परिदस्यन्ते इत्युक्ते कृञ् प्रत्ययस्य निमित्ताय नैव कल्प्यन्ते। कृञ् प्रत्ययनिमित्तानि नैव भवन्ति। तादृश द्विप्रत्ययान्त उपपदानि कृञ् प्रत्ययनिमित्तत्वेन नैव परिगण्यन्ते। तत्र च्यन्ताः परिदस्यन्ते अनाढ्यम् आढ्यं कुर्वन्त्यनेन अनाढ्यं करणम्। एतावत्पर्यन्तं परिदस्यन्ते इत्युक्तं। तदनन्तरम् उदाहरणेषु दत्तम्। अनाढ्यम् आढ्यं कुर्वन्ति अनेन। अनाढ्यम् आढ्यं कुर्वन्ति। वस्तुतः किञ्चित् श्रेष्ठं नास्ति। तदा श्रेष्ठं यन्नास्ति तत् श्रेष्ठं करोति अनेन। अनाढ्यं कुर्वन्ति बहुवचने वदामः। यत् श्रेष्ठं नास्ति तत् श्रेष्ठं कुर्वन्ति। आढ्यमित्युक्ते श्रेष्ठमिति वयं वक्तुं शक्नुमः। वस्तुतः यदि श्रेष्ठमस्ति तर्हि तस्य पुनः श्रेष्ठं किं कः वा करोति किं वा करोति किमर्थं वा करोति। किमपि श्रेष्ठं नास्ति उत्कृष्टं नास्ति। तथा अनुत्कृष्टम् अश्रेष्ठं किञ्चित् श्रेष्ठं कुर्वन्ति येन पदार्थेन तत् अनाढ्यं करणम्।
आढ्यं कुर्वन्ति निषेधः आढ्य अभावः कुत्र अस्ति प्रयुक्तमस्ति अनाढ्यम् आढ्यं कुर्वन्ति तत्र यदि वस्तुतः आढ्य एव अस्ति तस्य आढ्यत्वेन कारणं पुनः न सम्भवति इति कृत्वा प्रकृतौ आढ्याभावः वर्तते तद् बोधयितुं तत्र नञ्यपि योज्यते अनाढ्यम् आढ्यं कुर्वन्ति अनाढ्यम् इत्यत्र नञ् किं बोधयति इत्युक्ते वस्तुतः अत्र आढ्यस्वरूपगुणो नास्ति यस्मिन् आढ्यत्वरूपगुणो नास्ति तम् आढ्यत्वगुणविशिष्टेन कुर्वन्ति इत्यर्थे नञ् सहित आढ्यत्वं तत्र निमित्तत्वेन वर्तते नञ् तत्र अवश्यम् अपेक्षितं निषेधः अनाढ्यत्वम् अपेक्षितं केवलम् आढ्यत्वं तत्र न सम्भवति शब्दशक्ति स्वाभाव्य अभावात् शब्दशक्ति स्वाभाव्य इति तदेव शब्दशक्तिः तथा अस्ति यदि सः सम्पद्यते तथा करोति इत्युक्ते यदा यः नास्ति तदा एव तत्र तत् कल्पनाय तत् सम्पादनाय यतते यत् वस्तुतः वर्तते तस्य पुनः किं वा सम्पादयति कथं वा सम्पादयति तदेव अत्र काशिकामूर्ते उक्तम् द्वेः विकल्पेन विधानात् द्विविधाः च्व्यर्थाः च्व्यन्ताः अच्व्यन्ताश्च तत्र च्व्यन्ताः परिदृश्यन्ते एतावत्पर्यन्त अंशः सम्पन्नः अनन्तरम् उदाहरणेषु गम्यते अनाढ्यम् आढ्यं कुर्वन्त्यनेन आढ्यं करणम् असुभगं सुभगं कुर्वन्त्यनेन सुभगं करणम् अस्थूलं स्थूलं कुर्वन्त्यनेन स्थूलं करणम् अपलितं पलितं कुर्वन्त्यनेन पलितं करणम् अनग्नं नग्नं कुर्वन्त्यनेन नग्नं करणम् अनन्धम् अन्धं कुर्वन्त्यनेन अन्धं करणम् अप्रियं प्रियं कुर्वन्ति अनेन प्रियं करणम् इत्युदाहरणानि इदानीम् अत्र काशिकायां नाम दृष्ट्वा न्यासे पश्यामः केषां प्रश्नः वर्तते वा एवं किं महोदय तत्र प्रत्ययः एव नास्ति खलु तत्र किं प्रत्ययोऽपि नास्ति क्षु प्रत्ययोऽपि नास्ति नाम दीयते एवम् इदानीं कस्यचित् किमपि नाम नास्ति पूर्वम् उत्पन्नस्य बालस्य देवदत्त यज्ञदत्त इति नाम नास्ति इदानीं नाम देवदत्त यज्ञदत्त इति कृतं सत्यं परन्तु तत्र सूत्रं किमस्ति कृत्वस्ति योगे सम्पद्यकर्तरि च्विः कृत्वस्ति योगः तत्र अस्ति इति कृत्वा तत्र एवम् उदाहरणम् अशुक्लं शुक्लं कुर्वन्त्यनेन इत्यर्थे तत्र कृथापि योगः अस्ति नाम अदेवदत्तं देवदत्तं करोति इति यदा वयं वदामः तदा देवदत्ती कृत्वा देवदत्ती कारणम् इत्यादिकं वक्तुं शक्यते नाम्नः करणं नामकरणं तत्र द्विप्रत्ययः न दृश्यते अनामं क्षम्यताम् अनाम नाम करोति इत्युच्यते तर्हि किं भवति तत् पुनः द्रष्टव्यं महोदय न भवति तदेव तथा नामं शब्दः नकारान्तः अथवा तदा अव्ययं वा अस्ति तथा न वक्तव्यं भवतु वयम् अत्र न्यासादिषु पश्यामः तदनन्तरम् अस्माकम् इतोपि काचित् स्पष्टता भवेत् एवम् अच्वादिति बहुव्रीहिः न विद्यते च्विः यस्मिन् तत्र अच्वौ न विद्यते च्विः यस्मिन् यत्र च्विप्रत्ययो नास्ति तत्पुरुषो वा च्वेः अन्यः अच्विः च्वेः अन्यः अच्विः तस्मिन् अच्वौ इति द्विधा बहुव्रीहिं तत्पुरुषं च स्वीकृत्य विग्रहः उक्तः अच्व्यन्त इत्यर्थः अच्वौ इत्युक्तमिति कृत्वा अच्व्यन्ते इत्यर्थः इति वक्तव्यम् अच्व्यन्त इत्युक्ते तत्र सप्तमी द्रष्टव्या भवतु अच्वादिति तदेव च्व्यर्थः भवेत् च्विप्रत्ययः माभूत् च्विप्रत्ययः विकल्पेन भवति इत्युक्तं
अत्र च्विप्रत्ययः विकल्पेन भवति इति कृत्वा च्विप्रत्ययस्य अभावे च्विप्रत्ययस्य अर्थे सति तादृश अर्थविशिष्ट आद्यादिषु कर्मसु उपदेषु क्विन् धातुः क्विन् प्रत्ययो भवति इति अर्थः। तत्र चिन्त्य अच्वादिति आद्यादीनां विशेषणम् एवम् एकवचनं तु प्रत्येकं तैः अभिसम्बध्यते एवमेव दृष्टवन्तः। अच्वौ इति एकवचनमस्ति, अच्वौ इति एकवचनमस्ति चेदपि आद्यसुभवस्तुले इति प्रत्येकं प्रातिपदिकेन साकं सम्बध्यते। तेन आद्ये अच्वौ सुभगे अच्वौ इत्यादिभिः वर्णान्वयः कर्तव्यः। आद्यादिषु कर्तृविशेषणत्वम् आद्यादीनाम् अपाकरोति। आद्यादीनां कर्तृविशेषणत्वं नास्ति। आद्यादिषु कर्मसु उपदेषु आद्यादीनि कर्माणि भवेयुः। यदा आद्यादीनि कर्माणि भवन्ति तदा आद्यादिषु कर्मसु उपदेषु क्विन् धातुः करणे अर्थे क्विन् प्रत्ययो भवति इति आद्यादीनां कर्मत्वेन वक्तव्यम् इति उच्यते। करणे कारके इति करणे कारके इत्यनेनापि करणस्य उपपदत्वं निरस्यति। करणस्य उपपदत्वं नास्ति, कर्मणः एव उपपदत्वम्। अथेवं कस्मात् न विज्ञायते। अत्र पुनः अग्रे गतं करणे उपपदे आद्यादिषु कर्तृषु इति अत्र केचिदाहुः। पुनः अत्र अन्यः विषयः दृष्टः भवतु नाम तदनन्तरं पश्य शब्दप्रधानत्वं पुनः तेषां च्यन्तेषु अच्वावित्यपि प्रतिषेधः ज्ञायते। एकं क्षणं करणे कारके इत्यनेनापि करणस्य उपपदत्वं निरस्यति। अथेवं कस्मात् न विज्ञायते करणे उपपदे आद्यादिषु कर्तृषु इति तत्र केचिदाहुः नाम आद्यादिषु करणेषु उपपदेषु क्विन् धातुः कर्तरि क्विन् प्रत्ययः भवति इति किमर्थं वक्तुं न शक्नुमः। अतः कर्तरि कृत् इत्यस्ति इति कृत्वा अयं क्विन् प्रत्ययः कर्तरि एव भवतु। करणे इति अस्मिन् सूत्रे अस्ति खलु इत्युक्ते करणे इति अत्र आद्यादिषु अन्वेति। तेन आद्यादिषु करणविशिष्टेषु उपपदेषु क्विन् धातोः कर्तृर्थे क्विन् प्रत्ययः भवति इति किमर्थं वक्तुं न शक्यते इति महान् शराघातः। अत्र केचिदाहुः तस्य केचन मते एवं समाधानमस्ति। आद्यादयः अत्र शब्दप्रधानाः न च तथा भूतानां कर्तृत्वम् उत्पद्यते। आद्यादयः अत्र शब्दप्रधानाः आद्यादयः अत्र वर्तन्ते। एतेषु शब्दप्रधानाः सन्ति। तथा भूतानां न तथा भूतानां कर्तृत्वम् उत्पद्यते। एते शब्दप्रधानाः इति कृत्वा तेषां कर्तृत्वं न सम्भवति। इदानीम् आद्यं करोति इति वदामः तर्हि क्विन् धातोः कर्ता देवदत्तः अनाद्यं कञ्चन शिष्यम् आद्यं करोति इति वदामः। इदानीं यदा आद्यं करोति देवदत्तः इति वाक्यं वदामः तदा देवदत्तः कर्ता क्विन् धातोः आद्यं कर्म इति ज्ञातम्। इदानीं तथा अनुक्त्वा आद्य एव कर्ता इति यदा वदामः आद्य एव कर्ता इत्युक्ते किम् आद्यः करोति। देवदत्तः आद्यं करोति इति प्रयोगः नास्ति। आद्यः एव करोति। किं करोति? आद्यः किञ्चित् निपुणं कर्म करोति। आद्यः नाम निपुणः। निपुणः किं करोति? किमपि कर्म निपुणतया करोति। इति तथा वक्तुं शक्यते वा इति प्रष्टुः आशयः। इदानीं वयम् एतावत्पर्यन्तम् आद्यादिषु कर्मसु उपपदेषु क्विन् धातोः करणे अर्थे क्युन् प्रत्ययः भवति इत्यर्थम् उक्तवन्तः। परन्तु एवमेव किमर्थं वक्तव्यम्? यतः कर्तरि कृत् इति अस्ति, अतः क्युन् प्रत्ययः उत्सर्गतया कर्तृर्थे एव भवति। इदानीम् अस्मिन् सूत्रे यत् करणे इति पदं तत्र तत् आद्यादिषु विशेषणं भवति इति वयं पूर्वम् उक्तवन्तः।
तथा मास्तु करणे करणे उपपदे करणे उपपदे अथैव कस्मात् न विज्ञायते करणे उपपदे आद्यादिषु कर्तृषु करणे उपपदे आद्यः करोति अनेन इति वयं किमर्थं वक्तुं न शक्नुमः इति प्रश्नः। आद्यः करोति अनेन तर्हि आद्यं कुर्वन्ति अनेन इति वयं पूर्वम् उक्तवन्तः। इदानीं प्रश्नः कः आद्यः करोति अनेन इति वक्तुं शक्नुमः वा किमर्थं न शक्नुमः इति प्रश्नः। आद्यः करोति अनेन अनेन आद्यः शिष्यः अनेन कर्मणा करोति अनेन करोति आद्यः शिष्य एव करोति। प्रथमं विविच्य पश्यामः प्रथमं वाक्यं किमस्ति किमपि कार्यम् इदानीम् आद्यं करोति देवदत्तः अनाद्यम् आद्यं करोति देवदत्तः इति प्रथमं वाक्यम्। अनाद्यं शिष्यम् आद्यं करोति देवदत्तः इति प्रथमं वाक्यं स्वीकुर्मः। अनाद्यं शिष्यम् आद्यं करोति अनेन अध्यापनेन अनेन अध्यापनेन गुरुः देवदत्तः शिष्यम् अनाद्यम् आद्यं करोति इति एका स्थितिः। इदानीम् अन्यत् वाक्यं पश्यामः आद्यः करोति अनेन आद्यः शिष्यः आद्यः अनेन अध्ययनेन करोति। किं करोति इत्युक्ते धनादिकम् अर्जयति इति वदामः। इदानीम् उभयोः अर्थभेदः अस्ति। इदानीम् अन्यत्र एव अर्थः किमर्थं ग्राह्यः इत्येव अस्माकं विचारस्य तात्पर्यं। वयं सूत्रं व्याख्यानं च आश्रित्य अनाद्यं शिष्यम् आद्यं देवदत्तः गुरुः करोति इति उदाहरणं दृष्टवन्तः। आद्यं करणम् अध्ययनम् इत्यादिकं दृष्टवन्तः एव। इदानीम् अत्र व्याख्यायाम् आशङ्का एवं कृता करणे उपपदे आद्यादिषु करणे उपपदे करणे आद्यादिषु कर्तृषु करणे उपपदे आद्यादिषु कर्तृषु करणे उपपदे यत्किञ्चित् करणम् उपपदत्वेन भवेत् आद्यादयः कर्तारः भवेयुः तदा किं प्रत्ययः भवति इति वक्तुं किं शक्नुमः वा न वा इति प्रश्नः। आद्यादयः अत्र शब्दप्रधानाः न च तथा भूतानां कर्तृत्वम् उपयुज्यते। शब्दप्रधानत्वं च पुनस्तेषां च्यन्तेषु अच्वाविति प्रच्छेदः विज्ञायते। तदेव च्यन्तेषु अच्वाविति च्यन्तेषु अच्वौ इति उभयमपि अस्ति इति कृत्वा च्यर्थेषु अच्वौ इति उभयमपि अस्ति इति कृत्वा अत्र आध्यादेयः कर्म आध्यादेयः कर्माणि एव भवितुमर्हन्ति न तु कर्तारः इति ज्ञायते। एवं यदि एवं शब्द एव हि च्यन्तः भवति न अर्थः। शब्द एव च्यन्तः भवति। अच्वौ इत्यनेन किमुच्यते च्युप्रत्ययः नास्ति तर्हि च्युप्रत्ययः नास्ति तर्हि इत्युक्ते तत्र तात्पर्यं किं च्युप्रत्ययबोधकशब्दः नास्ति तर्हि इत्यर्थः। भिन्नः प्रत्ययः भवेत् इति नास्ति। शब्द एव च्युप्रत्ययान्तः अर्थस्तु च्यन्तः शब्द एव च्यन्तः भवति न अर्थः। अर्थः च्यन्तो न भवति। अर्थः कुत्रापि च्यन्तः न भवति।
प्रत्ययः विभिन्नप्रत्ययः न स्यात् कोऽपि प्रत्ययः अभूत् यदि अन्यः प्रत्ययः भवति तर्हि अत्र किं प्रत्ययः अपि न भवति अत्र प्रसक्तिप्रच्छेदः परिदासः उभयोः मध्ये किं स्वीकर्तव्यं द्विभिन्ने द्विसदृशे प्रत्यये परे इत्येकः अर्थः द्विभिन्ने भवति द्विसदृशे प्रत्यये परे इति नास्ति भवद्भिः किम् उच्यते द्विभिन्ने द्विसदृशे इति स्वीकृत्य द्विभिन्नः द्विसदृशः अन्यः कश्चन प्रत्ययः इति भवद्भिः उच्यते परन्तु तथा नास्ति द्विभिन्ने द्वौ सति न भवति तावदेव द्विप्रत्यये सति न भवति तावदेव द्विसदृशः अन्यः प्रत्ययः भवेत् इति नास्ति अच्वो इति केवलम् उच्यते तर्हि द्विप्रत्ययः न भवति चेदेव द्विप्रत्ययः न भवति चेत् किं भवति इति ज्ञायते परन्तु च्व्यर्थः भवेत् इति न ज्ञायते तत्र पुनः अस्माभिः पुनः लक्षणादिकं स्वीकृत्य द्विप्रत्ययः भवति चेदेव च्व्यर्थः भवति चेदेव द्विप्रत्ययः भवति द्विप्रत्ययः नास्ति चेत् च्व्यर्थोऽपि न भवति अतः अच्वो इति कथनेनैव च्व्यर्थः अस्ति इति पुनः मोहनीयम् उपलक्षणादिना ज्ञातव्यं भवति अध्याहर्तव्यं भवति तत् बहु गौरवं भवति तत्र एकं अत्र वयं न्यासे पश्यामः शब्दे च्यन्तः भवति नार्थः च्यन्तता शब्दस्य विद्यते न अर्थस्य एवं द्विप्रत्ययः शब्दः इति कृत्वा च्यन्तः अपि शब्द एव भवति च्विर्नाम कश्चन प्रत्ययः नाम शब्द चकारादि वर्णविशिष्टः प्रत्ययः च्विः इदानीं च्यन्तः इत्युक्ते किं च्युप्रत्ययान्तः शब्दः इदानीं सुप् इत्युक्ते कश्चन प्रत्ययः वर्णराशिः सुबन्तः शब्दः इत्युक्ते सुबन्तः इत्युक्तेपि शब्द एव अर्थः न भवति सुप् नाम शब्दः सुबन्तो नाम अर्थः इति वक्तुं न शक्यते सुप् इति यदा शब्दः इत्युच्यते सुबन्तोऽपि शब्द एव भवति अर्थः इति वक्तुं न शक्यते शब्दे एव च्यन्तः भवति नार्थः च्यन्तता शब्दस्यैव विद्यते न अर्थस्य च्यन्तता द्विप्रत्ययान्तता शब्दस्यैव भवति अर्थस्य न भवति यथा नाम सुबन्तः शब्दः सुप् शब्दः सुबन्तः अर्थः इति वक्तुं न शक्यते सुप् शब्दः भवति तर्हि सुबन्तः अपि शब्दः एव भवेत् सुप् नाम शब्दः सुबन्तः अर्थः इति वक्तुं न शक्यते तथा तत्र यद्येते अर्थप्रधानाः स्युः चर्थेषिति विशेषणम् अनुपन्नं भवति अच्वार्थि च प्रच्छेदः अनर्थकः परिदासोऽपि अनर्थकः स्यात् पर्युदसनीयाभावात् कथं पुनः शब्दप्रधानानां प्रत्ययार्थविशेषणत्वं नोपपद्यते शब्दस्य अकर्तृकत्वात् अनुपत्ति चेन्न तस्यापि आधी इत्येवं शब्दः सुखयति सुभगशब्दः सुखयति इत्यादि प्रयोगेषु कर्तृत्वदर्शनात् व्याख्यानादेव अत्र अर्थनिश्चयः अर्थवेश्यः अत्र तत्त्वबोधिं पश्यामः अनेन आध्यादिकम् उपलब्धुं दर्शयति कारणकारके इत्यनेन कारणस्य प्रत्यार्थत्वम् अतएव कस्मात् न विज्ञायते यद्येते लोहितादि लोहितादि धात्वे तस्य सम्बन्धः नास्ति लोहितादि दाच्यः चष्यु इति कश्चित्युक्तं लोहितादिगणे सुशब्दः अस्ति वा न इति द्रष्टव्यं तदन्यत्
प्रकृतिगणः एव तथापि लोहितगणे प्रायः वर्णवाचिनः एव सन्ति इति अहं स्मरामि। लोहित प्रायः तदेकवारं द्रष्टव्यं महोदय। इदानीम् अहं न स्मरामि। इदानीम् अत्र डाच् अपि नास्ति खलु। अव्यक्तानुकरणात् अवराधात् अनितो डाच् इत्यस्ति। अत्र अनुकरणं किमपि नास्ति। डाच् प्रत्ययः अव्यक्तानुकरणं अर्थसाम्यं भवितुमर्हति, परन्तु अत्र न्यासे तस्य स्पर्शः अक्षरशः न दृश्यते। इतोपि अग्रे पठामः तर्हि अस्माकं स्पष्टता भवितुमर्हति। एकवारम् अत्र पदमञ्जरीं पश्यामः। अत्र पदमञ्जर्यां किमार्थम् अथ एवं कस्मान् न विज्ञायते। करणे उपपदे आध्यादिषु कर्तृषु इति न्यासे यः प्रश्नः स एव प्रश्नः पदमञ्जर्यामपि कृतः उच्यते। श्रद्धे इति वचनात् आध्यादिशब्दाः स्वरूपप्रधानाः न च शब्दानां कर्तृत्वम् उपपद्यते। आध्यादिशब्दाः स्वरूपप्रधानाः न च शब्दानां कर्तृत्वम् उपपद्यते। ननु च श्रवणेन करोति सुखम् आद्यशब्दः इत्यत्र शब्दस्यापि कर्तृत्वं सम्भवति। एवं तर्हि व्याख्यानात् तथा नाश्रीयते। इदानीम् अत्र किमुच्यते, आद्यादयः आद्यसुभगस्थूल इत्यादि पदानि सन्ति। तानि सर्वाणि पदान्यपि नाम कर्तृसंज्ञकानि एव वदामः। नाम आद्यादिषु कर्तृषु कृन्धातुः प्रत्ययः भवति इति किं प्रत्ययः भवति वदामः। तथा उच्यते तर्हि आद्यादिशब्दः स्वरूपप्रधानः। स्वरूपप्रधानः इत्युक्ते आद्यादयः शब्दाः अत्र उक्ताः इति कृत्वा ते एव अत्र शब्दस्वरूपाणि गृह्येरन्। तानि शब्दस्वरूपाणि गृह्येरन्। स्वरूपं शब्दस्य अशब्दसंज्ञा इति नियमेन, स्वरूपं शब्दस्य अशब्दसंज्ञा इति नियमेन आद्यादिशब्दस्वरूपाण्येव गृह्येरन्। यदि आद्यानि शब्दस्वरूपाणि एव गृह्यन्ते तदा तेषां कर्तृत्वं न सम्भवति। आद्यः शब्दस्वरूपं किं करोति? आद्यः शब्दस्वरूपं कर्ता इति वक्तुं न शक्नुमः इति एका युक्तिः दर्शिता। ननु च श्रवणेन करोति सुखम् आद्यशब्दः इत्यत्र शब्दस्यापि कर्तृत्वं सम्भवति। एकम् उदाहरणं नाम आनीतम्। आद्यशब्दे एव अत्र कर्ता अस्ति। श्रवणेन करोति सुखम्। नाम श्रवणेन करोति इत्युक्ते केवलं श्रवणमेव सुखं जनयति। केवलं श्रवणमात्रमेव तत्र सुखस्य कारणं। सङ्गीतादिकं नाम अथवा शुभवार्तादिकं। शुभवार्तायाः वा सङ्गीतस्य श्रवणमात्रेण सुखोत्पत्तिः भवति खलु। अतः शब्दस्वरूपस्यापि अत्र कर्तृत्वम् अस्ति इति उच्यताम्। इत्युक्ते यदि क्वचित् तथा सम्भवः अस्ति इति उच्यते तदा अत्र व्याख्यानात् आद्यादिषु नाम कर्मसु उपपदेषु इत्येव वक्तव्यं। व्याख्यानमेव अत्र शरणम् इति अत्र पूरितम्। एवं तर्हि व्याख्यानात् तथा न आश्रीयते। आध्यादिनां कर्तृत्वं न अङ्गीक्रियते। आध्यादिनां कर्मत्वमेव अङ्गीक्रियते। नाम पूर्व न्यासोक्तविचारः एव किञ्चित् पदान्तरैः विविच्य प्रदर्शितं पदमञ्जर्याम्। इदानीम् अत्र कौमुदी मूले वा व्याख्यानेषु वा अस्य सम्बन्धः अस्ति वा न वा इति पश्यन्तु। क्षम्यताम्, अस्माकम् एकघण्टात्मकः कालः जातः, परन्तु एकं सत्रं न जातम्। न जातमित्युक्ते वयं वस्तुतः पश्यामः तर्हि न सम्भवति। अत्र एकं क्षणं भवेत्। कौमुदीतः पूर्वं पुष्पन्तः इत्युक्त्वा बालमनोरमं पश्यामि। अत्र द्विप्रत्ययसत्वात्
न किमिति भावः अग्रे आर्ध्यकरणमिति इतोपि किञ्चित् आर्ध्यसुभगस्थूलफलितलग्नान्तु तेषां सप्तानां द्वन्द्वात् सप्तमी भवतु किमिति करणे वाच्येति शेषः करणादिकरणयोश्चेति ल्युडपवादोऽयं भवतु कर्तरि इति तु अत्र न सम्पद्यते कर्तरि इति तु अत्र न सम्पद्यते नाम कर्तरि किं प्रत्ययः भवति इति स्वीकुर्मः सिद्धान्तः उक्तः कारणम् अत्र किमपि अत्र नोक्तम् अत्र अभूततत्त्वावृत्ति चर्तेषु इति अभूततत्त्वाविषये इत्यर्थः आर्थिकरणमिति लिङ्ग्विस्टिक् परिभाषा आर्थिशक्ति उपपदे यदा किं तदापि किञ्चनव्यस्य इति कस्मिन् एतदेव रूपं भवति अत्र तत्त्वबोधिन्यामपि अस्मिन् विषये किमपि नोक्तम् कर्तरि इत्युक्ते अत्र न सम्पद्यते इत्युक्ते बालमनोरमः पूरितमध्ये किमपि नोक्तम् एकं अत्र प्रौढमनोरमा इति पश्यन्तु बहूनि दिनानि सम्पन्नानि इमानि पुस्तकानि उद्घाट्य वस्तुतः कारणे किमिति दत्तं परन्तु कारणे इत्यस्य अन्वयः कुत्र इत्येव इदानीं सन्देहस्य कारणम् कारणे इति कुत्र अस्ति मध्ये अस्ति इत्युक्ते आर्धिसुभगस्थूलफलित इत्यादीनाम् अनन्तरं च्व्यर्थेषु अचो इति उभयमपि आद्यादीनामेव विशेषणं च्व्यर्थेषु अचो इति उभयमपि आद्यादीनामेव यथा विशेषणं तथा नाम कारणे अपि आद्यादीनामेव विशेषणं भवतु यदा उत्सर्गसूत्रं कर्तरि कृत् इत्यस्ति इति कृत्वा अयम् एकः विचारः सिद्धान्तः न वा इति अग्रे ज्ञास्यति किमर्थम् आर्धिसुभगस्थूल कुल्यः कारणे क्युन् इत्यस्ति परन्तु आशङ्का एवं भवितुम् अर्हति खलु क्विन् धातोः क्युन् भवति कस्मिन् अर्थे कत्र अर्थे तदान्यत् नाम तत्र क्युन् विषये उक्तमस्ति अस्माकम् अपेक्षितविचारः नास्ति सः तदेव अत्र प्रौढमनोरमायां पश्यन्ति तस्मिन् प्रौढमनोरमाः पाठात्मानुसृता अम्ब आर्धीकरणं रूपं लुक्युनोः तुल्यं वः सत्यं न च क्युनि ह्रस्वो स्याताम् इति वाच्यं मास्तु लुडति अस्मिन् विषये किमपि न आर्धीकरणम् इति रूपं लुक्युनोः तुल्यं न च तदेव अग्रे उच्यते न च क्युनि ह्रस्वो स्याताम् इति वाच्यं क्युनिप्रत्ययः भवति तर्हि नुमागमः ह्रस्वस्य भवेत् इति वाच्यम् अव्ययपरिदासात् अनव्ययस्येति वक्तव्यं नाम अनव्ययस्य इत्युक्तम् इति कृत्वा च्व्यन्तस्य अव्ययत्वाच्च च्विप्रत्ययान्तस्य अव्ययत्वमस्ति गुरियादि च्वि डाचश्च इत्यनेन गच्छसंज्ञा स्वरादिपातमपि इत्यनेन अव्ययसंज्ञा तत्सर्वं भविष्यति अथवा च्विप्रत्ययान्तम् अव्ययम् अतः अत्र अव्ययत्वात् ह्रस्वप्रसक्तिः अपि न भवति न च क्युनि उपसमासो विशेषः ल्युच्यपि गतिसमाससम्भवात् उभयोरपि नित्यत्वाविशेषात्
न च स्त्रीस्प्रत्यये विशेषः इदानीं सूत्रे क्षणौ संख्यानेन च नीतस्तुल्यत्वात् नापि स्वरे विशेषः कथञ्चिदपि स्वरे वा स्त्रीप्रत्ययविषये वा अथवा नुम् ह्रस्वविषये वा कुत्रापि ल्युक्षिणोः रूपविशेषः रूपभेदः नास्त्येव ल्युटि लित्स्वरेण क्युनि लित्स्वरेण च कुञः उदात्तत्वेन अविशेषात् न च उत्तरार्धत्वम् अत्ववित्यस्ति वाच्यम् केवल उत्तरार्धत्वे तत्रैव ब्रूयात् तदेव यदि उत्तरार्धमिदं पदम् इत्युच्यते तर्हि अस्मिन् सूत्रे किमर्थम् उत्तरार्धं तर्हि उत्तरसूत्रे एव भवेत् इति प्रश्नः सः प्रश्नः अत्रापि कृतः तेन एतदुक्तमः भाष्यमते इति भाष्यवार्तिकस्वारस्येन ल्युडिष्टः इति निर्णीते अत्वावित्यस्य केवल उत्तरार्थत्व अवगत्य स्वीकर्तव्यमिति भावः तावदेव उत्तरार्थमित्येव तस्मिन् विषये उक्तम् वयं यदर्थम् इदं पश्यामः तत्तु न ज्ञातं तत्तु अत्र नास्ति प्रवर्तमनोरमे नास्ति एकं क्षणं रविचन्द्रविषयकमपि उद्घाटयामः अत्र अस्माकं सम्बन्धः इति उक्तमः प्रधानम् इच्छ दिवाविभांश आदायं सन्ति किमिति एकं क्षणम् अहं पश्यामि तदेव अत्र किमुक्तं वयं यत् प्रौढमनोरमायां दृष्टवन्तः तदेव अत्र तत्त्वबोधिन्याम् उक्तम् आर्चिशक्ते उपपदे यदा किन्नु तदा किच्चनव्यस्य ह्रस्वेन एतदेव रूपम् आर्चीकृतं जनयति नन्विः शुनः अभावेपि कर्णादिकर्मिणश्चेत् द्युता भवितव्यमिच्छाः विषये समर्थ्यते तथा हि आर्चीकरणमिति ल्युट् तुल्यं न च क्युनि पुंसस्सो स्याताम् इति वाच्यम् अनव्यस्येति परिभाषा द्वियादि क्रीडाचस्येति निपातसंज्ञकेन जन्तस्य अव्ययत्वात् न च क्युनि उपपदमध्ये नित्यसमासः लभ्यते ल्युच्यतेन ल्युचितु नेति वाक्यं ल्युच्यपि गच्छमासस्य सम्भवः तथापि नित्यसमासत्वात् न च स्त्रीप्रत्ययविशेषः ल्युटि इदानीमिति सूत्रेण क्युनि तत्रैव क्युनोपसंख्यानमिति नीपस्तुल्यत्वात् नापि स्वरे विशेषः ल्युटि लित्स्वरेण क्युनि लित्स्वरेण च कुञः उदात्तत्वविशेषः न च उत्तरार्थत्वं तदेव वयं भाष्यमते तु अक्षन्ते इति अग्रे उक्तम् भाष्यवार्तिक तत्र किमुक्तमित्युक्ते भाष्यवार्तिकस्वरसेन ल्युडिष्टः इति केवल उत्तरार्थत्वं लभ्यते अतः तद्विरोधात् वृत्तिकृन्मतम् अयुक्तमिति कैयटः वृत्तिकृन्मतम् अयुक्तं काशिकाकाराणां मतं युक्तं नास्ति इति कैयटः भाष्यवार्तिकविरोधः अस्ति कृत्वा अत्र काशिकाको वचनं न स्वीकर्तव्यं युक्तं न भवति इति कैयटः प्रदीपव्याख्याने एवं उक्तवान् इति तत्र तात्पर्यम् अस्माकं सम्बद्धः विषयः तत्रापि नास्ति तदेव इतोपि विवेचनीयं चिन्तनीयम् अग्रिमकक्षायामपि इदमेव पश्यामः भवताम् यदि आसक्तिः अस्ति तर्हि अस्माकम् एवमेव भवति एकं सूत्रम् उद्घाटयामः तदपि घण्टायां न सम्पद्यते यदि शक्यते तर्हि श्वः कक्षा भवतु वा यतः परश्वः अत्र मम सोदरी अन्ये सर्वेपि आगच्छन्ति अतः अत्र गृहे किञ्चित् कोलाहलः भवितुमर्हति परश्वः कक्षा मास्तु तत्स्थाने श्वः कक्षा भवतु श्वः
अस्मिन्नेव समये 8 मेलिष्यामः। यदि शक्यते तर्हि अहं किञ्चित् पूर्वं दृष्ट्वा आगच्छामि, अन्यथा अस्मिन्नेव समये पश्यामः। वस्तुतः अद्य कुत्रापि पुस्तकस्पर्शस्य अवकाशः एव नासीत्। पुस्तकस्पर्शस्य इत्युक्ते शास्त्र व्याकरणपुस्तकस्पर्शस्य अवकाशः नासीत्। अहम् अन्यत्र नाम मग्नः जातः। अतः यदि समयः भवति तर्हि पृथक् अहं दृष्ट्वा आगच्छामि, अन्यथा वयम् अस्मिन्नेव समये पश्यामः। भवन्तः अपि एकवारं पुनः पूर्वं दृष्ट्वा आगच्छन्तु, तदा अस्माकम् इतोपि स्पष्टता भवितुमर्हति। अस्तु, वयम् अग्रिमकक्षायां श्वः मेलिष्यामः। केषां प्रश्नः अस्ति तर्हि प्रष्टुं शक्यते। एवम्। अन्ये भवतु, वयं श्वः मेलिष्यामः।
రేపు పెట్టా పాట నేను పెట్టా రేపు 8 గంటలకైనా రేపు ఎవరు రాడు అందుకనే ఎల్లుండి వచ్చేసుకుంటారు కుటుంబం వచ్చి అనిపిస్తావా